उमामहेश्वरस्तोत्रम् नमः शिवाभ्यां नवयौवनाभ्यां परस्पराश्लिष्टवपुर्धराभ्याम् नगेन्द्रकन्यावृषकेतनाभ्यां नमो नमः शङ्करपार्वतीभ्यां नमः शिवाभ्यां सरसोत्सवाभ्यां नमस्कृताभीष्टवरप्रदाभ्यां नारायणेनार्चितपादुकाभ्यां नमो नमः शङ्करपार्वतीभ्याम् नमः शिवाभ्यां वृषवाहनाभ्यां विरिञ्चिविश्वेन्द्रसुपूजिताभ्यां विभूतिपाटीरविलेपनाभ्यां नमो नमः शङ्करपार्वतीभ्यां नमः शिवाभ्यां जगदीश्वराभ्यां जगत्पतिभ्यां जयविग्रहाभ्यां जम्भारिमुखैरभिवन्दिताभ्यां नमो नमः शङ्करपार्वतिभ्याम् नमः शिवाभ्यां परमौषधाभ्यां पञ्चाक्षरीपञ्चरञ्जिताभ्यां प्रपञ्चसृष्टिस्थितिसंहृताभ्यां नमो नमः शङ्करपार्वतीभ्यां नमः शिवाभ्याम् अतिसुन्दराभ्याम् अत्यन्तमासक्तरुदं भुजाभ्याम् अशैषलोकैकहितं कराभ्यां नमो नमः शङ्करपार्वतीभ्याम् नमः शिवाभ्यां कलिनाशनाभ्यां कङ्कालकल्याणवपूर्धराभ्यां कैलासशैलस्थितदेवताभ्यां नमो नमः शङ्करपार्वतीभ्यां नमः शुभाभ्याम् अशुभाभहाभ्याम् अशैषलोकैकविशेषिताभ्याम् अकुण्ठिताभ्यां स्मृतिसंवृताभ्यां नमो नमः शङ्करपार्वतीभ्याम् नमः शिवाभ्यां रथवाहनाभ्यां रविन्दुवैश्वानरलोचनाभ्यां राकाशशाङ्काभमुखाम्बुजाभ्यां नमो नमः शङ्करपार्वतीभ्यां नमः शिवाभ्यां जटिलं धराभ्यां जरामृतिभ्यां च विवर्जिताभ्यां जनार्दनाब्दोजभवपूजिताभ्यां नमो नमः शङ्करपार्वतिभ्याम् नमः शिवाभ्यां विषमेक्षणाभ्यां बिल्वच्छदा मल्लिकदामभृद्भ्यां शोभावतीशान्तवतीश्वराभ्यां नमो नमः शङ्करपार्वतीभ्यां नमः शिवाभ्यां पशुपालकाभ्यां जगत्त्रयैरक्षणबद्धभृद्भ्यां समस्तदेवासुरपूजिताभ्यां नमो नमः शङ्करपार्वतीभ्यां स्तोत्रं त्रिसन्ध्यं शिवपार्वतीभ्यां भक्त्या पठे द्वादशकं नरोय स सर्वसौभाग्यफलानि भुक्ते शतायुरन्ते शिवलोकमेति शतायुरन्ते शिवलोकमेति इति श्रीमच्छङ्कराचार्यविरचितम् उमामहेश्वरस्तोत्रं सम्पूर्णम् ॐ नमः शिवाय